उत्तरपीठिकाधा इतीदं कीर्तनेयस्य केशवस्य महात्मनः नाम्नं सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम् एधं शृणुयालस्यं यस्यापि परकीर्तेत् न शुभं प्राप्नुं किञ्चित् सोमत्रयः च मानवः वेदान्तको ब्राह्मणस्याक्षत्रियो विजयी भवेत् वैश्योदनसमृद्धिस्यात् शूद्रः सुखमाप्नुयात् धर्मादे प्राप्नुयात् धर्मम् अदादे चात्ममाप्नुयात् कामान् वाप्नुयात् कामे प्रजादे चाप्नुयात् प्रजाः भक्तिमान् यशोत्काय सुधिसद्गमसत्मानसः सहस्रं वासुदेवस्य नाम्नमेतत् प्रकीर्तयेन् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रेयमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं कश्चिदाप्नोति वीर्यं तेजस्य विन्दति भवच्च रोगो धृतिमान् बलरूपगुणान्वितः रोगात् मुच्यते रोगात् भद्रो मुच्येत बन्धनान् भयान्मुच्येत भीतस्य मुच्येतापन् आपदः गान्यतिरथ्यासु पुरुषः पुरुषोत्तमं स्थवर्णावसहस्रेण रुचं भक्तिसमन्वितः वासुदेवश्रयो मच्चो वासुदेवपरायण सर्वपापविशुद्धात्मा याति ब्रह्मसनातनः न वासुदेवभक्तारम् अशुभं विद्यते क्वचित् जन्ममृत्युजराव्याधिभयं नैवोपजायते इमं समं मदीयानः श्रद्धाभक्तिसमन्वितः युज्येतात्मसुखक्षान्तिः श्रीदुतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानं भक्तानां पुरुषोत्तमे दौस्यचन्द्रार्कनक्षत्रं कं दिश्वभोर्महोदधिः वासुदेवस्य वीर्येण धृतानि महात्मनः सस्रासुरगन्धर्वं सैक्षोरकराक्षसं जगद्वसेव ततेजं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजोबलं धृतिः वासुदेवात्मकाल्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्व